इदानीं अहम् अध्यक्षमहोदयं मार्गदर्शनं करोतु इति प्रार्थयामि। आदरणीय चंद्रशेखर महोदय, कार्यक्रमे प्रांत सम्मेलने उपस्थिताः सर्वे ज्येष्ठाः भगिन्यः युवानः कार्यकर्तारः च अत्र मया किमपि वक्तव्यं नास्ति। सामान्यतः संस्कृतभारत्याः कार्यक्रमेषु अथवा अन्यत्रापि समापनम् इति एका पद्धतिः अस्ति। अस्माकम् इतोपि एका विशिष्टपद्धतिः, अन्ते एकं गीतं भवेत् इत्यादि अस्माकम् एका पद्धतिः। तदनुगुणं एषः कार्यक्रमः प्रचलति। दिनद्वयम् अत्र यथा चंद्रशेखर महोदय उक्तवान्, आश्रमस्य उत्तमवायुमण्डलं, स्वादिष्टं भोजनं, परस्परं प्रियवाक्यानि, उपविशति चेत् निद्रा आगच्छति, तादृश एक सुन्दरः परिसरः। तन्मध्ये अस्माकं सम्मेलनं समाप्तिं गच्छत् अस्ति। समाप्तप्रायं 10 निमेषः भवद्भिः किञ्चित् उपवेष्टव्यः। अनन्तरं यथा नन्दनभट्टेन उक्तं, वयं सर्वे अस्माकं कार्यक्षेत्रं गमिष्यामः। महान् सन्तोषः। वयं सर्वे दिनद्वयम् अत्र स्थित्वा प्रेरिताः इति अहं भावयामि, उन्नीताः इति अहं भावयामि। इत्युक्ते अत्र परस्परचर्चा, वायुमण्डलम् इत्यादि कारणेन वयं किञ्चित् उन्नयनं प्राप्तवन्तः इति अहं भावयामि। सहजं यदा एकत्र मिलामः सहजतया एकः सन्तोषः भवति। बहुकालानन्तरं परस्परमेलनं यदा भवति सहजतया एकः आनन्दः भवति। तत्र प्रश्नः एव नास्ति। यथा गृहे विवाहः भवति इति चिन्तयतु, बान्धवाः आगच्छन्ति, एक आनन्ददायकं वातावरणं भवति। अत्र इतोपि अधिकं किञ्चित् वेदिकातः अपि ज्ञानस्य अपि समाराधनं भवति, भोजनशालातः अपि समाराधनं भवति इति कारणतः आनन्दद्वयम् अत्र अस्ति। पुनः सायङ्काले आनन्दसभा अपि आसीत् इति कारणतः वयं सर्वे प्रेरिताः। यथा महोदयेन उक्तं, वर्षत्रये एकवारं परस्परमेलनं भवेत् इति, तदर्थमेव उत्साहवर्धनार्थं वयं सर्वे कार्यं कुर्मः अस्माकं क्षेत्रे। तद् कदाचित् क्षेत्रे यदा कार्यं कुर्मः तत्तु बहु लघुस्वरूपं भवति खलु। बालकेन्द्रं चालयामि, प्रतिदिनं तदेव बालाः, ते एव बालाः आगच्छन्ति, तानेव श्लोकान् पाठयामः, तानेव तर्जनान् वाक्यानि वदामः। तेन अस्माकं कदाचित् ते तावदेव वा संस्कृतम् इति भवितुम् अर्हति। यदि अत्र आगमनेन अहम् एकः न, एतादृशः वयं बहवः स्मः इति एकः भावः। तदर्थम् अपि एतादृशसम्मेलनं। कदाचित् एवमपि भवति, दिनद्वयं ह्यः अद्य कदाचित् श्रुतानि एव बहुवारं श्रुतानि स्युः। कतिचन शब्दान् वयं संस्कृतभारती प्रवेशानन्तरं शृण्वन्तः एव स्मः। कार्यकर्ता, सङ्घटनं, कार्यकर्तृनिर्माणं, संस्कृतसम्भाषणम्, इतोपि तादृशशब्दाः सन्ति। बालकेन्द्रं, पत्रालयद्वारा संस्कृतं, गीताकेन्द्रं। प्रायः अत्र आगमनानन्तरं वेदिकातः अपि एतादृशशब्दाः 10 वारं श्रुताः इति अहं चिन्तयामि। यः गोष्ठ्याम् आगच्छति तस्य मुखात् तदागच्छत्येव। मित्राणि, यद्यपि कदाचित् अस्माकम् उपविष्टानाम् एषा स्थितिः भवितुम् अर्हन्ति। आरम्भगोष्ठ्याम् एषः अपि उक्तवान्, अनन्तरगोष्ठ्याम् आगतवान्, एषोपि तदेव वदति इति।
वस्तुतः एतद् आवश्यकमस्ति। अस्माकं जन्मनि अहं चिन्तयामि अस्माकम् एतदेव अस्ति, संस्कृतेन भाषणं करणीयं, पत्रालयद्वारा संस्कृतस्य छात्रसङ्ग्रहः करणीयः, एतदेव अस्माभिः बहुवारं श्रोतव्यं, तदेव करणीयमस्ति। अतः पुनः पुनः एका घटना मम मनसि आयाति। वयं सर्वे जानीमः, संघस्य संस्थापकः अस्ति डॉक्टर जी महोदयः, डॉक्टर केशव बलिराम हेड्गेवार इति नागपुरे संघस्य नाम राष्ट्रीय स्वयंसेवक संघस्य संस्थापनां कृतवान्। कदाचित् सः एवमेव भाषणे हिंदू इति शब्दः आगच्छत्येव। कदाचित् तस्मै एकं भाषणं दत्तवन्तः, तादृशविषयः आसीत्, तत्र हिंदू इति विषयः अथवा शब्दः नागच्छेत् इति, तादृशविषयः कश्चन दत्तः। तत्रापि सः हिंदू इति विषयम् आनीतवान् इति अहं श्रुतवान्। तद्वत् संस्कृतभारती कार्यकर्तारः वयं ज्येष्ठाः ये सन्ति तेषां सर्वेषां मुखे एतद् आगच्छत्येव। किं संस्कृतेन सम्भाषणं, सङ्घटनं, कार्यकर्तृनिर्माणं, पत्राचारद्वारा संस्कृतं, बालकेन्द्रं, तानि एव शब्दाः, ते एव शब्दाः पुनः पुनः आयान्ति। अस्मिन् जन्मनि सामान्यजनानां समीपं गन्तुम् एते शब्दाः आवश्यकाः एव, आरम्भस्तरः एतदेव अस्ति। अतः एते शब्दाः पुनः पुनः प्रयुज्यन्ते अस्माभिः। अस्माकं क्षेत्रेपि एतादृशमेव कार्यं करणीयं भविष्यति। समाजे तु वायुमण्डलं बहु अनुकूलकरमस्ति इति वयं जानीमः, बहु अनुकूलकरमस्ति। हाँ, कदाचित् अस्माकं मनसि चिन्ता भवितुम् अर्हति तथा नास्ति, परन्तु अस्ति। प्रतिदिनं तादृश उदाहरणानि अद्यत्वे वयं द्रष्टुं शक्नुमः। संस्कृतसप्ताहः भवति चेत् अद्यत्वे प्रधानमन्त्री महोदय PMO आफीस् तः अपि संस्कृतेन ट्वीट् करोति। गत 5-6 दिनेभ्यः पूर्वं संस्कृतविषये किमपि एक दयानिधि मारन् महोदयः संस्कृतविषये धनं न दातव्यं किमर्थम् इति सः प्रश्नं कृतवान्। ओम बिर्ला महोदय, वयं सर्वे तद् वीडियो दृष्टवन्तः। तावत् समाप्तं। तदनन्तरं समग्रदेशतः यः उक्तवान् दयानिधि मारन् महोदय, तस्य कृते ट्वीट्स् द्वारा सन्देशः गच्छति, पत्रद्वारा सन्देशः गच्छति, मेल् द्वारा सन्देशः गच्छति, पत्रिकासु प्रतिदिनम् उत्तरभारते सर्वत्र प्रकाशनानि जायमानानि सन्ति। किम् पुतलादहनं चलति, पुतला इत्युक्ते ज्ञायते किल, प्रतिकृतिदहनं चलति, शोभायात्रा चलति तस्य विरुद्धम्। एतत् सर्वं किं द्योतयति? समाजे संस्कृतस्य विषये या भावना अस्ति, इत्युक्ते एषा प्राचीनकालस्य, इत्युक्ते बुलक् कार्ट् युगस्य भाषा इति यादस्ति, तद् न, एषा भाषा आवश्यकी अद्यत्वे इति भावः जनेषु आगच्छत् अस्ति। अतः एव खलु एतादृश परिवर्तनानि। एकः अस्माकं सम्भाषणशिबिरम् आगतवान्। सः बहु बुद्धिमान् छात्रः। अकस्मात् कुत्रापि सम्भाषणशिबिरस्य सः दृष्ट्वा सम्भाषणशिबिरम् आगतवान्, सम्भाषणं पठितवान्। इतोपि सम्भाषणशिबिरस्य पाठ्यक्रमं दृष्ट्वा तस्य आसक्तिः वर्धिता, गीताकेन्द्रं प्रविष्टवान्, गीतां पठितवान्। तत्र व्याकरणम् इति विषयः तेन ज्ञातः, व्याकरणं पठितवान्। सः बुद्धिमान् इति कारणतः बहु शीघ्रं पाणिनि अष्टाध्यायी अध्ययनं कृतवान्। इदानीम् एकः ऐप् अपि निर्माणं कृतवान्। सः कुत्र अस्ति? अमेरिकादेशे अस्ति, अमेरिका इंग्लैंड देशे अस्ति, नीलेशः इति, अत्र जानीमः। तस्य एकः ऐप् अपि अस्ति। एवम् अस्माकम् आन्दोलनेन प्रविष्टाः बहवः एतादृशाः संस्कृतमपि पठितवन्तः। समाजे एतादृश अनुकूलवायुमण्डलानि, एतादृश दशाधिकानि सन्ति, अहम् अत्रैव वक्तुं शक्नोमि। एवं समाजे एतादृश वायुमण्डलम्, अनुकूलवायुमण्डलम् अस्ति। प्रकटनं कदाचित् अस्माकं क्षेत्रे अद्य भवेत्, श्वः भवेत्, एकवर्षानन्तरं भवेत्, परन्तु जनानां मनसि तु संस्कृतम् आवश्यकम् इति भावः दृश्यते।
कदाचित् अस्माकं मनसि दुःखं तदर्थमपि भवति, यदा वयं सम्भाषणशिबिरं कुर्मः इति गच्छामः, सम्भाषणशिबिरमस्ति आगच्छन्तु, तदा एकसप्ताहस्य परिश्रमानन्तरमपि एकः एव आगच्छति। वयं किं चिन्तयामः, जनानाम् अद्यत्वे संस्कृतविषये इच्छा नास्ति इति वयं चिन्तयामः। तथा न मित्राणि, भवान् यदा इच्छति जनाः न इच्छन्ति, जनानाम् इदानीं मानसिकता नास्ति, श्वः आगच्छन्ति एव ते। इदानीं किं भवति, अहं यदा इष्ट्वा गतवान् तदा तेषाम् अन्यकार्याणि स्युः। अतः समाजे संस्कृतविषये अनुकूलकरवायुमण्डलम् अस्ति एव। एतादृशपरिस्थितौ कार्यकर्त्रा सता अस्माभिः किं करणीयम् इति विषयः। अत्र बहून् अंशान् वयं चर्चितवन्तः। मम भासते एकः विषयः, तपः करणीयम्। महोदय अपि तं शब्दं प्रयुक्तवान्, तपः करणीयम्। मम स्थाने मम क्षेत्रे किमपि अपेक्षां विना। सामान्यतः संस्कृतस्य विषये एकः आक्षेपः अस्ति। सामान्यतः अहमपि बहुत्र दृष्टवान्। किमित्युक्ते किञ्चित् भाषायाम् एक नैपुण्यं प्राप्तवान् इति चिन्तयति, तदा तस्य किञ्चित् व्याकरणं जानाति, 10 सूत्राणि जानाति, तर्हि सः एवम् आसीत्, अनन्तरम् एवं भवति सः तस्य गमनं। भाषायां किञ्चित् सामर्थ्यम् आगच्छति चेत् अहङ्कारः आगच्छति। संस्कृतभारती कार्यकर्तॄणाम् अस्माकं एषः अहङ्कारः कदापि नागच्छति, कदापि नागन्तव्यः। यदि सः अहङ्कारः आयाति, स्वयं पतनस्य आरम्भः भवति, संस्कृतस्यापि पतनं भवति, संस्कृतस्य। अतः अस्माभिः मम स्थाने मौनेन कार्यं, मम किमपि स्थानं नावश्यकं, मानं नावश्यकं, कीर्तिः नावश्यकी, किमपि नापेक्षितम्। अहं मम स्थाने मौनेन बालकेन्द्रं चालयामि। तत्र ये बालाः आगच्छन्ति तेषां कृते पाठनं करोमि। मन्दं मन्दं 100 श्लोकान् सर्वे छात्राः जानीयुः तथा प्रयासं करोमि। मन्दं मन्दम् अमरकोशं पाठयितुं शक्नोमि वा? 10 छात्राः अमरकोशं कतिचन अध्यायानाम् अध्ययनं कुर्वन्ति। एवम् एतत् कर्तुं 10 वर्षाणि आवश्यकानि भवन्ति। भवतु न, अहं प्रयासं करोमि। पत्राचारद्वारा संस्कृतम् अहम् एकं केन्द्रम् आरम्भं करोमि। ये आगच्छन्ति तेभ्यः पाठयामि। मन्दं मन्दं वर्षाभ्यन्तरे 100 छात्रान् करोमि, वर्षद्वयाभ्यन्तरे 100 छात्रान् पाठयामि। एवम् एतादृशः तपः। अहम् एकम् उदाहरणम्, अत्र एतादृश उदाहरणानि अत्र आन्ध्रेपि सन्ति। एकम् उदाहरणं कर्णाटकस्य वक्तुमिच्छामि। एका भगिनी, सा तस्याः पुत्रः विवाहितः अभवत्, पुत्र्याः विवाहः अभवत्। इतः परं किम् इति चिन्तयन्ती आसीत्। तदा संस्कृतभारत्याः परिचयः जातः। शिबिरम् आगतवती। शिबिरम् आगत्य अनन्तरं सा पाठनम् आरब्धवती। पाठनं नाम पठनं, शास्त्रपठनं कृतवती। सा अलङ्कारे विद्वत् कृतवती, वेदान्ते विद्वत् कृतवती। विद्वत् इत्युक्ते एक ट्रेडिशनल् शास्त्राध्ययनस्य एका व्यवस्था, तद् पठितवती सा। गृहिणी पुत्रयोः विवाहानन्तरम् इदानीं तस्याः शिष्याः सहस्रशः सन्ति। 1000 छात्राः सन्ति चेदपि इदानीमपि पाठयति। यत्किमपि वदतु, शास्त्रं पाठयतु, अस्तु, सम्भाषणं पाठयतु, अस्तु, सुरसरस्वतीसभा इति शङ्करमठस्य अस्ति, पाठयतु, अस्तु, पत्राचारद्वारा संस्कृतं पाठयतु, न मम बालाः लघु अस्ति, पाठयतु, अस्तु, मम गृहं प्रेषयतु, सर्वेभ्यः पाठयतु। अत्र कन्नडभाषायाः एका उक्तिः अस्ति, एका गृहिणी मनः करोति चेत् एका शाला उद्घाटनम् इव इति। तथा एकस्याः गृहिण्याः मातुः सामर्थ्यम्। अतः वयं सर्वे तादृशसमर्थशालिनः एव। तथा वयम् अस्माकं स्थाने तपः कुर्मः चेत् बहु परिवर्तनानि कर्तुं शक्नुमः। समाजे तु अनुकूलवायुमण्डलं प्रतिदिनं दृश्यते, इतः परम् अधिकं भवति। यथा इदानीम् अत्रैव उक्तवन्तः, एकं संस्कृताध्यापकं ददातु। अत्र कर्णाटकेपि वयम् एकत्र प्रान्तसम्मेलनं कृतवन्तः। गत्वा प्रान्तसम्मेलनम् इति उक्तवन्तः, अनुक्षणम् अनुमतिं दत्तवन्तः। समापनसमये दिने ते उक्तवन्तः, एकं पूर्णकालिकं ददातु, वयम् अत्रैव तस्य व्यवस्थां कुर्मः इति।
वयं किं कृतवन्तः पश्यामः इत्युक्त्वा अनन्तरं गायब अनन्तरं 2-3 वर्षानन्तरं पुनः सम्मेलनं करणीयम् अभवत् तदर्थं पुनः तत्रैव गतवन्तः तदा यः व्यवस्थापकः महोदय आसीत् महोदय वयम् एवम् उक्तवन्तः भवान् तु स्पन्दनं न कृतवान् इदानीं सम्मेलनम् इति पुनः आगतवान् अस्तु वयं तु अवसरं दद्मः सम्मेलनार्थम् अवसरं दत्तवन्तः सः 2000 जनेभ्यः व्यवस्थां कृतवन्तः गणपति सच्चिदानन्द आश्रमः मैसूरे अस्ति भवन्तः सर्वे जानन्ति पुनः ते सम्मेलनानन्तरं तस्य महोदयस्य नाम तदपि भवन्तः जानीयुः गणपति सच्चिदानन्द आश्रमे एकः आचार्यः अस्ति रमणमूर्ति महोदय जानाति किं न ते स्वामिनः वंशी कृष्णघनपाठी महोदय तमे स एव स उक्तवान् सम्मेलनं पुनः समाप्तं स्वामिनः सर्वविध आनुकूल्यानि कल्पितवन्तः इदानीं वा किञ्चित् चिन्तयन्तु अत्र अस्माकं मठे बहवः आगच्छन्ति तेभ्यः पाठयितुं वयम् एकां व्यवस्थां कर्तुम् इच्छामः एकं जनं ददातु अस्तु महोदय अस्माकं हस्ते पूर्णकालिकः पुत्रः अस्ति अस्तु प्रयत्नं कुर्मः इति पुनः गायब इत्युक्ते उद्देशपूर्वकं न किमपि कर्तुं न शक्यते एषा स्थितिः पुनः इदानीम् अस्मिन् वर्षे वयं तत्रैव गतवन्तः सम्मेलनं कर्तुं ते आनुकूल्यं कल्पितवन्तः एवं बहुधा अस्माभिः किं शिरः अवनमय्य दूरे गच्छन्तः भवितव्यं भवति अग्रिमेषु दिनेषु अतः मम निवेदनमस्ति वयं यदि स्थाने स्थाने कार्यं कुर्मः तर्हि निश्चयेन बहून् योजयामः अध्यापकान् सर्वान् निर्मातुं शक्यते अतः बहु कार्यं करणीयं समाजे वायुमण्डलम् अधिकं जायमानमस्ति तेन अग्रे कार्यकर्तॄणाम् उपरि प्रेशर् यः लोकल् कार्यकर्ता अस्ति तस्य उपरि प्रेशर् आगच्छति विद्यालयतः दूरवाणी आगच्छति महोदय अस्मिन् वर्षे वयं संस्कृतस्य आरम्भं कुर्मः एकम् अध्यापकं प्रेषयतु वयं 20,000 दद्मः 30,000 दद्मः अतः भवान् सूचयतु कति रूप्यकाणि दातव्यानि एवमपि स्थितिः अस्ति अतः अस्माकम् उत्तरदायित्वं बहु अस्ति तदर्थं किं करणीयं स्थाने स्थाने योजनीयाः तपः करणीयम् इति एकः विषयः द्वितीयः विषयः संस्कृतभारती 81 मध्ये एव आरम्भः जातः सर्वदा दिनेश कामत् महोदय वदति स्म सः यदा प्रविष्टवान् सङ्घटनम् अहम् एकः एव श्वेतकेशी अस्मि अन्ये सर्वे युवकाः सन्ति इति वदति स्म संस्कृतभारती यूनां सङ्घटनम् इति सः गर्वेण वदति स्म परन्तु इदानीं तु परिवर्तितम् इदानीं तदा अहमपि युवकः आसम् ममपि इदानीं किञ्चित् आयुः चन्द्रशेखर महोदयः सर्वेपि संस्कृतभारती मन्दं ज्येष्ठानां सङ्घटनमपि अस्ति परन्तु संस्कृतभारत्याः आयुः न्यूनं स्यात् अत्र यदि पश्यामः 50-50 अस्ति युवानः अपि सन्ति ज्येष्ठाः अपि सन्ति आवश्यकः गृहे ज्येष्ठाः अपि भवेयुः युवानः अपि भवेयुः सर्वविधाः भवेयुः तदा एव सङ्घटनं सम्यक् मार्गे गच्छति परन्तु युवानः अपि अस्माकं सङ्घटने अस्माकं नगरे अस्माकं जनपदे युवानः आनेतव्याः युवानः सन्ति चेत् उत्साहः अधिकः भवति सर्वकार्याणि ते वयं किं करणीयम् इति चिन्तनसमये ते सर्वं समर्पयन्ति युवानः आवश्यकः तद्विषये अपि अस्माभिः सर्वैः बहु चिन्तनीयम् इति मम भासते आन्ध्रे अपि एतस्मिन् विषये बहु आवश्यकता अस्ति इति मम प्रवासे अनुभवबलेन अहं पश्यन् अस्मि अन्तिमम् एकं विषयं भवतां सर्वेषां सम्मुखे निवेदनं वा आग्रहः वा न जानामि संस्कृतकार्यं सम्यक् भवितव्यं बहूनि सम्भाषणशिबिराणि भवितव्यानि इत्यादि भवितव्यानि चेत् पूर्णकालिकः आवश्यकः आन्ध्रे कति पूर्णकालिकाः सन्ति एकः अपि नास्ति इति स्थितिः अस्ति पूर्णकालिका इत्युक्ते कः यः स्वविद्याभ्यासस्य अनन्तरं
विस्तारकः इति वदामः। एकवर्षानन्तरम् एक विद्याभ्यासस्य अनन्तरम् एकवर्षं वर्षद्वयं सः कार्यं करोति, अनन्तरं स्वजीवनं गच्छति। उदाहरणार्थम् अत्र सीताराममहोदयः स्वविद्याभ्यासस्य अनन्तरम् एकवर्षं सः कार्यं कृतम्। एतादृशः 10,000 सन्ति। कर्णाटके 500 सन्ति। अतः अत्रापि आवश्यकः खलु केषाम् उत्तरदायित्वम्। अतः ये युवानः सन्ति तेषु मम निवेदनं, मम अध्ययनस्य अनन्तरम् आचार्यसमाप्तं भवति, BA समाप्तं भवति, अनन्तरम् एकवर्षं चन्द्रशेखर महोदय अस्ति, महोदय एकवर्षम् अहं समयं ददामि संस्कृतार्थं। कार्यं किं? यत्र प्रेषयन्ति तत्र गत्वा शिबिरचालनं, पत्रालयद्वारा संस्कृतस्य पाठनं, बालकेन्द्रचालनं, गृहेषु गमनं, भोजनं, संस्कृतेन सम्भाषणं, तदेव अस्माकम् एकवर्षकार्यम्। अन्यत् किमपि कार्यं नास्ति। तदर्थं या आवासव्यवस्था, भोजनव्यवस्था, मार्गव्ययस्य व्ययस्य सर्वमपि संस्कृतभारती करोति। गौरव स्यालरी न ददाति, सेवारूपेण एकवर्षं कनिष्ठ न्यूनातिन्यूनम् एकवर्षं कार्यं करणीयम् इति युवसु मम विज्ञप्तिः। द्वितीयं, ये अत्र ज्येष्ठाः वयं स्मः, इदानीम् उदाहरणार्थं तिम्मसमुद्रतः प्राचार्यमहोदयः अस्ति, रामचन्द्रमहोदयः, अन्ये बहवः ज्येष्ठाः अत्र सन्ति, गृहिण्यः सन्ति। अस्माकं सम्पर्के बहवः युवानः भवन्ति। एकः अध्यापकः मनः करोति चेत् सः प्रतिवर्षं 5 जनान् प्रेषयितुं शक्नोति। अध्यापकस्य वचनं छात्राः शृण्वन्ति न इति वक्तुं न शक्नुमः। उत्तमकार्यार्थम् अस्माभिः प्रेरणा देया, गन्तव्यं। सामान्यतः एकवारं वदामः गच्छतु न, गमनपर्यन्तं फालोअप् करणीयं। केवलं पूर्णकालिकविषये इति अहं न वदामि, अध्ययनविषये अपि तेषां तदपि फालोअप् करणीयं। डिग्री समाप्तं गतवान् इति न, अग्रे किं पठति, एतत् पठतु, कुत्र पठति, तत्र गन्तव्यं चेत् किं करणीयं, तत्र मम परिचितः अस्ति, तत्र गच्छतु, तस्मै एतादृशमपि करणीयं। सर्वविधसहायं करणीयं। विस्तारकरूपेण गच्छतु इति अपि अध्यापकैः। ज्येष्ठाः सन्ति, कदाचित् अस्माकं गृहं प्रति कार्यार्थम् आगच्छन्ति कर्मकराः, तेषां पुत्राः भवन्ति, किं करणीयं न जानन्ति। डिग्री समाप्य अनन्तरं किं कुर्वन्ति, अथवा PU समाप्य कुत्रापि JCB ड्रैवर् भवति, अथवा किमपि पेण्ट् कार्यार्थं गच्छति। इत्युक्ते पठनार्थं धनं न भवति, कोऽपि मार्गदर्शकः न भवति। अतः जीवनीयं पठितुम् इच्छा न भवति। केचन तादृशाः पठितुम् इच्छा न भवति, अथवा सम्यक् मार्गदर्शनं न भवति, त्यजन्ति, कार्यार्थं गच्छन्ति, आजीवनं कर्मकररूपेण कार्यं कुर्वन्ति। यदि अस्माकं सम्पर्के तादृशाः आगच्छन्ति, एकवर्षं वर्षद्वयं 5 वर्षाणि संस्कृतभारत्याम् आगच्छेत्, सः अग्रे उत्तमकार्यकर्ता भवति, तावदेव न उत्तमजीवनं करोति। सेंट्रल संस्कृत यूनिवर्सिटी लेक्चरर अपि भवितुं शक्नोति। तादृशाः सन्ति। अस्माकं सामान्यपरिवारतः आगतवान्, संस्कृतभारत्याः पूर्णकालिका अभवत्, अनन्तरं लेक्चरर जातः। एतादृशाः सन्ति। संस्कृतभारतीं प्रति आगमनेन तस्य जीवने महत् परिवर्तनम् आगच्छति। अतः पूर्णकालिकाः आवश्यकाः। आन्ध्रप्रदेशे एकः अपि नास्ति। अस्मिन् वर्षे मम निवेदनमस्ति, न्यूनातिन्यूनं 5 जनाः, अति न्यून, अहं पृष्टः, अति न्यून। तिरुपति अस्ति, तिम्मसमुद्र अस्ति, जिल्लेलमूडि अस्ति, अन्ये अपि जूनियर् कलाशालाः भवन्ति। सामान्यतः मैक्सिमम ड्रापौट्स् जूनियर् कलाशालायां, जूनियर् द्वितीय PUC समापयन्ति छात्राः, अग्रे पठनं न कुर्वन्ति, किं करणीयम् इति न जानन्ति, कर्मकररूपेण कुत्रापि गच्छन्ति। एषा दुस्थितिः आन्ध्रेपि अस्ति इति अहं भावयामि। अधिकांशाः अग्रे पठनार्थं न गच्छन्ति। अतः वयं सर्वे गभीरतया चिन्तयामः, पूर्णकालिकरूपेण विस्तारकरूपेण अस्माभिः प्रेषणीयाः इति
मम निवेदनमस्ति भवतः अपि अनन्तपुरतः एकः वा स्वयं पूर्णकालिका आसीत् इति कारणतः भवान् नयनं प्राप्तवान्। अतः ये सत्य वयं सर्वे चिन्तयामः जानीमः पूर्णकालिकस्य आवश्यकता। सो एतावदेव। महान् सन्तोषः भवन्तः सर्वे अत्र उपस्थाय दिनद्वयं स्थितवन्तः। अग्रिमेषु दिनेषु कार्यक्षेत्रे वयं सर्वे सम्यक् कार्यं कृत्वा आन्ध्रप्रदेशं ग्रामपर्यन्तं वयं कार्यं नयामः। तावदेव विनिवेद्य अहं विरमामि। धन्यवादः।